Hare Krishna Mataji, you can start. Okay, thank you, Mataji. Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Mangalacharan. Om Ajnanatimirandhasya Jnananjanashalakaya Chakshur Unmilitam Yena Tasmai Sri Gurave Namaha. Sri Chaitanya Manobhishtam Bhutali स्वयं रूप कदा मह्यं ददाति स्वपदान्तिकं वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरुन् वैष्णवांश्च श्रीरूपं साग्रजातं सगणरघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधा कृष्णपादान् सगणललिता श्रीविशाखान्वितांश्च हे कृष्ण करुणा सिन्धु दीनबन्धो जगत्पते गोपेश गोपिका कान्ता राधाकान्त नमोऽस्तु ते तप्त काञ्चन गौराङ्गी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनीति नामिने नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर स्वामी श्रीवासादि गौर भक्त वृंदा हरे कृष्णा कृष्ण कृष्णा हरे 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 रामा राम राम हरे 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 कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे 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 कृष्णा। All glories to Disciplic Succession Foundation Acharya, His Divine Grace, A.C. Bhaktivedanta Swami Srila Prabhupada ki jai, His Holiness Jai Pataka Swami Guru Maharaj ki jai, and Temple President His Grace Namanishta Das Prabhuji ki jai, ISKCON Mangaluru. We are starting with 700 shloka recitation today. Hare Krishna everyone. Bhagavad Gita Mahatmya by Adi Shankara. Hare Krishna. Bhagavad Gita Mahatmya by Adi Shankaracharya. Text 1. Gita Shastramidam Punyam Ya Pathet Prayata Puman Vishnu Padam Avapnoti Bhayashoka Divarjitaha. One who with a regulated mind recites with devotion the Bhagavad Gita scripture, which is the best, attend to a holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from the mundane qualities based on fear and lamentation. Hare Krishna. Text 2. गीताध्ययनशीलस्य प्रणयमपरस्य च नैव शान्तिः पापानि पूर्वजन्म कृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. Hare Krishna. Text 3. Maline mochanam pumsam jalasnanam dine dine
Sakrit-gītamrita-snānam samsāra-mala-nāshanam. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of material life is altogether vanquished. Hare Krishna. Text 4. Gita Sugita Kartavya Kimanya Shastra Vistaraihi Yasvayam Padmanabhasya Mukha Padmad Vinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it is not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially because it is spoken by the Supreme Personality of Godhead. Hare Krishna. Text 5. Bharatamrita sarvasvam Vishnuvaktra vinishritam Gita gangodakam pitva Punarjanmana vidyate. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata emanating from the holy lotus mouth of Lord Vishnu, one will never take rebirth in the material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. Hare Krishna. Text 6. Sarvopanishado gavo dogdha gopala nandanaha partho vatsa sudhir bhokta dugdham gitamritam mahat. All the Upanishads are like a cow, and the milker of the cow is Lord Sri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotees of fine tastic intellect are the drinkers and enjoyers of that milk. Hare Krishna. Text 7. Ekam Shastram Devakiputra Geetam Eko Devo Devakiputra Eva Eko Mantrastasya Namani Yani Karmapyekam Tasya Devasya Seva. There need be only one holy scripture, the divine Gita sung by Lord Sri Krishna, only one worshipable Lord, Lord Sri Krishna, only one mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, and only one duty, devotional service unto that supreme worshipable Lord Sri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna. Thank you very much. Om Namo Bhagavate Vasudevaya. Om Sri Krishna Parabrahmane Namaha. Srimad Bhagavad Gita Adah Pradhamodhyayaha Arjuna Vishada Yogaha Dhritarashtra Uvacha Dharmashetre Kurukshetre Samaveta Yuvachavaha Mamakam Pandavachaiva Kima Kurvata Sanjaya. Sanjaya Uvacha Drishtva tu Pandavanikam Vyudam Duryodhana Sada Acharyam Raja Vachanam Abravit Pasyetam Panduputranam Acharya Mahatim Chamum Vyudam Drupada Putrena Tava Sishyena Dhimata Atra Sura Maheshwasa Bhimarjuna Samayuti Yudhano Viratascha Drupadascha Maharadaha Dushtaketu Chekitanaha Kasirajasya Viryavan Kuruchi Kunti Bhojascha Saibhascha Narapungavaha Yudhamanyascha Vikranta Uttamojascha Viryavan Sobhadro Draupateyascha Sarva eva Maharataha Asmakantu Vishishtaye Thani Bodhati Jottama Nayaka Mama Sainyasya Sangyartam Tan Bravimite
भवान् भीष्मश्च कर्णश्च कृपश्च समतिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्ति सदैव च अन्ये च बहुवः सूरा मदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां फलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनोदोच्चैः शङ्खं दद्मो प्रतापवान् तदशङ्काश्च वीर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्ता सशब्दस्तु मुलोऽभवत् ततः शेतैर्युक्ते महति स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यो शङ्को प्रदद्मुदुः पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषो मणिपुष्पकः काश्यस्य परमेश्वासा शिखण्डी च महारथः दुष्टद्युम्नो विराटश्च सात्यकिच्चा पराजितः द्रौपदेयाश्च सर्वसः पृथ्वीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथ्वीं चैव तुमुलो व्यनुनादयन् अध व्यवसितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृते शस्त्रसम्पाते धनुरुद्यम पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोर्भयोर्मध्ये रथं स्थापयमेच्युत यावदेतानिरीक्षेऽहं यादुकामानवस्थितान् कर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेश्येऽहं ययेत्रेऽत्र समागताः धार्तराष्ट्रास्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोर्भयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महिषिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्येत् स्थितान् पार्थ पितॄनदा पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तदा श्वशुरान् सुहृदश्चैव सेनयोर्भयोरपि तान् समीक्ष स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवं स्वजनं कृष्ण युयुत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपदुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् वकश्चैव परिदह्यते न च शक्नोम्यवस्थितां भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि अत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवतेन वा येषामर्थे काङ्क्षितं नो
राज्यं भोगासुखानि च तयिमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्रा तदैव च पितामहा मातुला स्वसुरा पौत्रा श्याला सम्बन्धिनस्तदा एतान्न हन्तुमिच्छामि नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यश्च यतो किं नु मकीकृते निहत्य दार्तराष्ट्रान्नः कापि स्याश्च पापमेवाश्रयेदस्मान् अद्वैताना तथायिनः तस्मात् न हत्वा वयं हन्तुं दार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनं स्याम माधव यद्यपेते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रदोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मा सनातनाः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽपि भवत्युत अधर्मापि भवात् कृष्ण पतुष्यन्ति कुलश्रियः श्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः संकरो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां पिण्डोदकक्रियाः दोषैरैते कुलज्ञानां वर्णसङ्करकारकैः उस्याद्यन्ते जातिधर्मा कुलधर्माश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यानुशुश्रुमा अहो बत महात्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुच्यता यदि मामप्रतीकारम् अस्राश्रं शस्त्रपाणयः दाताराष्ट्रारणे हन्युं तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्त्वा जनसङ्ख्ये रथोपस्थ उपाविशत् विसृज्य ससरं चापं शोकसंविघ्नमानसः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः हरे कृष्णा हरे हरे कृष्णा कृष्णा हरे कृष्ण कृष्णा कृष्णा कृष्ण हरे कृष्ण हरे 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 राम हरे हरे राम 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 हरे हरे राम हरे राम राम हरे हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 कृष्णा हरे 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 कृष्णा हरे कृष्ण राम हरे कृष्ण राम हरे राम हरे राम हरे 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 राम कृष्ण हरे राम कृष्ण राम हरे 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 भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय ओम नमो भगवते वासुदेवाय श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः संजय उवाच तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्गम् अकीर्तिकरमर्जुन क्लैव्यं मां स्मगमः पार्थ नैतत्त्वयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्मम् अहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि हलोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न च एतद्विद्म कतरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिता प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहृतः स्वभावः प्रक्षामि त्वां धर्मसम्मूढचेताः
यश्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् न हि प्रपश्यामि ममापनुद्यात् उच्छोकमुक्षोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेश परन्तपः न योत्स इति गोविन्दम् उक्त्वा तूष्णी बभूवः। तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरभयोर्मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः न त्वेवाहं जातु नासन् न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायनो नित्यांस्तांस्थितिश्चक्स्व भारत। यं हि न व्यथयन्त्येते पुरुषं पुरुषर्षभ समदुःखं सुखं धीरं सोमर्तत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सत उभयोरपि दृश्योऽन्तस्त्वनयोस्तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततम् विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यस्यैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं यायनम् अजमव्ययम् कथं स पुरुषः पार्थ कङ्घातयति हन्तिकम् वांसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्योऽहम् अदाह्योऽहम् अक्लेद्योऽहम् अशोष्य एव च नित्यः सर्वगतस्थाणोरचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मात् एवं विदित्वेनं नानुशोचतुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैव शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थेन त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि ध्यान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चित् एनम् आश्चर्यवत् इति तथैव चान्य आश्चर्यवच्चैनम् अन्यः शृणोति श्रुत्वापि एनं वेद न चैव कश्चित् देहि देहि नित्यमवद्योऽहं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मापि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्ध्यात् श्रेयोऽन्यच्छत्रियस्य न विद्यते यश्रया चोपपन्नं स्वर्गद्वारम् अपाव्रतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यं सङ्गग्रामं न करिष्यसि ततः स्वधर्मकीर्ति च हित्वा पापमवाप्स्यसि अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययाम् संभवावितस्य चाकीर्तिं मरणादितिरिच्यते भयात् रणात् उपरतं मन्यस्यन्ते त्वां महारथाः
येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाक्ष्य वादांश्च बहून् वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्य ततो दुःखतरन्नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा भोक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। हरे कृष्ण। हरे कृष्ण माताजी। हरे कृष्ण। दुःख दुःखे समे कृत्वा लाभालाभौ जय लाभौ जय जय जय। ततो युद्धाय युञ्जस्व नैवं पापमवाप्स्यसि। एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन। बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रवदन्त्या विपश्चितः वेदवातरतः पार्थ नान्यदस्तीति वादिनः। कामात्मनः स्वर्गपरः जन्म कर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां तया पाहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते। त्रैगुण्यविषया वेदः निस्त्रैगुण्यो भवार्जुन। निर्द्वन्द्वो नो नित्यसत्त्वस्तो निर्योगक्षेम आत्मवान्। यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूमा ते सङ्गोऽस्त्वकर्मणि। योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते। दूरेण ह्यावरं कर्म बुद्धियोगात् धनञ्जय। बुद्धौ शरणमन्विच्छ कृपणः फलहेतवः। बुद्धियुक्तो जाहतीह उभे सुकृतदुष्कृते। तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्तः पदं गच्छन्त्यनामयम्। यदा ते मोहकलीलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते यथा स्थास्यति विनिश्चला समाधावचला बुद्धिः तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव। स्थिताधि किं प्रभाषेत किमासीत व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्यैवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वानुद्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थिताधिर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहः तत्तत् प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते छायं कूर्माङ्गूनानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधोऽभिजायते
क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशो, बुद्धिनाशात् प्रणश्यति। रागद्वेषविमुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादामधिगच्छति। प्रसादे सर्वदुःखानां हानिरसोऽप्यजायते, प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना, न चाभावयतः शान्ति अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो नु विधीयते, तदस्य हरति प्रज्ञां वायुर्नामीवाम्भसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी, यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। अपूर्यमाणामचला प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत्, तद्वत् कामायं प्रविशन्ति सर्वे, स शान्तिमाप्नोति न कामकामी। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः, निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति, स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण हरे हरे कृष्ण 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 राम कृष्ण राम हरे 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 कृष्ण राम हरे कृष्ण हरे कृष्ण राम कृष्ण राम हरे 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 राम हरे हरे राम राम हरे राम राम हरे राम हरे राम हरे हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे हरे राम राम हरे राम हरे राम हरे राम हरे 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 कृष्ण राम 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 हरे राम हरे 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 श्री दीपा माता जी। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मां नियोजयसि। नेटवर्क इश्यू। Hare Krishna. चित्रा माता, you may take up श्री दीपा माता जी Yes, प्रॉब्लम। yes, Mataji. Hare Krishna. Vyameshrenev माताजी हरे vakyena. कृष्ण माताजी। Okay, Mataji, continue. Hare Krishna. मे ऐ ऑडिबल? Yes, yes, you are. Hare Krishna. श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां, न कर्मणामणारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते, न च सन्न्यासनादेव सिद्धिं समधिगच्छति, न हि कश्चित् क्षणमपि यातु तिष्ठत्य कर्म कृतुं, कार्यते ह्यवशः कर्म सर्वप्रकृतिजैर्गुणैः, कर्मेन्द्रियाणि संयम्य ययास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते अर्जुन, कर्मेन्द्रियैः कर्मयोगः असक्तस्त विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः, शरीरयात्रा ते न प्रसिद्ध्येद कर्मणः, यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर, सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः, अनेन प्रसविष्यत्वम् एष वोस्त्विष्टकामधुक्, देवान् भावयतानेन ते देवा भावयन्तु वः, परस्परं भावयन्तः श्रेयः परमवाप्स्यताम्। इष्टान् भोगान् हि वो देवा दस्यन्ते यज्ञभाविताः, तैर्दत्तान प्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः, यज्ञशिष्टासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः, भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात्, अन्नाद्भवन्ति भूतानि पर्जन्य
यज्ञादन्न सम्भवः यज्ञात् भवन्ति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः आघ्नायुरिन्द्रिया रामो मोघं पार्थ स जीवति यस्मात् स्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्म नैव हि संसिद्धिः आस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थासि कर्तव्यं त्रिषु लोकेषु किञ्चिनाम् नानवाप्तमवाप्तव्यं वर्तयेव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मण्यतन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुर्मे लोकान् न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः सक्तः कर्मण्यः विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तदा सक्तः चिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानं कर्म संगिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान्न कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्त्येतेऽपि कर्मभिः ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्नवशमागच्छेत् तौ हयस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन्न वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनमिह वैरिणं धूमेन व्रियते वह्निः यथा दर्शो मलेन च यतोल्भेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च इन्द्रियाणि मनोबुद्धिः तस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाण्याधौ नियम्य भरतर्षभं पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परन्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः हरे कृष्ण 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 हरे हरे राम हरे कृष्ण हरे हरे राम हरे राम राम
कृष्ण। ॐ श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह धनुर्विश्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्ट परन्तप स एवायं मया तेऽद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम् एतद् विजानीयाम् तम् आदौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवात्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति माम् एति सोऽर्जुन वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणः कर्म विभागशः तस्य कर्तारम् अपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्ष्यसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् यस्य सर्वे समारम्भाः कामः सङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तम् आहुः पण्डितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छया लाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतः सङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते
ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवम् एवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियानन्ये समः संयमाग्निषु जुह्वति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणाकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशिता व्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुत्वा प्राणायामपरायणाः अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेप्येते यज्ञविदः यज्ञशपितकल्मषाः यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कुतोऽन्य कुरु सत्तम एवं बहुविधा यज्ञाः वितता ब्रह्मणो मुखे कर्मजान् विद्दितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद् यज्ञाः ज्ञानायज्ञपरन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषानि द्रक्ष्यस्यत्यात्मतोऽग्मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यतैधांसि समित्नोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मति विन्दति श्रद्धवा लभते ज्ञानं तत्परः संयमेतीन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धदानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परः न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्संज्ञानाशिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः हरे कृष्णा कृष्ण कृष्णा हरे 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 राम राम हरे हरे राम राम हरे राम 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 हरे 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 कृष्ण हरे हरे कृष्ण कृष्णा कृष्ण हरे कृष्ण हरे हरे राम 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 हरे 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 कृष्ण हरे हरे कृष्ण राम हरे राम कृष्ण राम हरे राम हरे कृष्ण माता जी।
Yes, Mataji. Go ahead. ఓం నమో భగవతే వాసుదేవాయ. ఓం శ్రీకృష్ణ పరమాత్మనే నమః. అథ పంచమోऽధ్యాయः కర్మ సన్యాస యోగः. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససే. యచ్ఛ్రేయయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. శ్రీభగవాన్ ఉవాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. జ్ఞేయः స నిత్య సన్యాసీ యో న ద్వేష్టి న కాంక్షతి. నిర్బంధో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సాంఖ్యయోగో పృథక్ బాలాః ప్రవదంతి న పండితాః. ఏకమప్యాస్థితః సమ్యక్ ఉభయోర్విందతే ఫలం. యత్ సాంఖ్యై ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే. ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతే. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయోగతః. యోగయుక్తో మునిర్బ్రహ్మా న చిరేణాధిగచ్చతి. యోగయుక్తో విశుద్ధాత్మా విజితాత్మా జితేంద్రియః. సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్. పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ అస్నన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహన్ ఉన్మిషన్ నిమిషన్నపి. ఇంద్రియాణీంద్రియార్థేషు వర్తంత ఇతి ధారయన్ బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః. లిప్యతేన స పాపేన పద్మపత్రమివాంభసా. కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగినః కర్మ కుర్వంతి సంగం త్యక్త్వాత్మశుద్ధయే. యుక్తః కర్మ ఫలం త్యక్త్వా శాంతిమాప్నోతి నైష్ఠికీం. అయుక్తః కామకారేణ ఫలే సక్తో నిబధ్యతే. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి. నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః. న కర్మ ఫల సంయోగం స్వభావస్తు ప్రవర్తతే. నా దత్తే కస్యచిత్ పాపం న చైవ సుకృతం విభుః. అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. జ్ఞానేన తు తదజ్ఞానం యేషాం నాశితమాత్మనః. తేషామాదిత్యవత్ జ్ఞానం ప్రకాశయతి తత్పరం. తద్బుద్ధయస్తదాత్మానః తన్నిష్టాస్తత్పరాయణాః. గచ్చన్త్య పునరావృత్తిం జ్ఞాన నిర్ధూత కల్మషాః. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని. శుని చైవ స్వపాకే చ పండితాః సమదర్శినః. ఇహైవ తైర్జితః సర్గో తేషాం సామ్యే స్థితం మనః. నిర్దోషం హి సమం బ్రహ్మ తస్మాత్ బ్రహ్మణి తే స్థితాః. న ప్రహృష్యేత్ ప్రియం ప్రాప్య నో ద్విజేత్ ప్రాప్య చ ప్రియం. స్థిర బుద్ధిరసమ్మూఢో బ్రహ్మవిద్ బ్రహ్మణి స్థితః. బాహ్యస్పర్శే స్వసక్తాత్మా విందత్యాత్మని యత్సుఖం. స బ్రహ్మయోగయుక్తాత్మా సుఖమక్షయమశ్నుతే. ఏ హి సంస్పర్శజా భోగా దుఃఖయోనయ ఏవ తే. ఆద్యంతవంతః కౌంతేయ న తేషు రమతే బుధః. శక్నోతి హైవ యః సోఢుం ప్రాక్శరీర విమోక్షణాత్. కామక్రోధోద్భవం వేగం సయుక్తః స సుఖీ నరః. యోऽन्तः సుఖోऽन्तరారామः తథాంతర్జ్యోతిరేవ యః. స యోగి బ్రహ్మ నిర్వాణం బ్రహ్మభూతోऽధిగచ్చతి. లభంతే బ్రహ్మ నిర్వాణం ఋషయః క్షీణ కల్మషాః. ఛిన్నద్వైతాయతాత్మానః సర్వభూతహితే రతాః. కామక్రోధ విముక్తానాం యతీనాం యతచేతసాం. అభితో బ్రహ్మ నిర్వాణం వర్తతే విదితాత్మనాం. స్పర్శాన్ కృత్వా బహిర్బాహ్యాం చక్షుశ్చైవాంతరే భ్రువోః. ప్రాణాపానౌ సమౌ కృత్వా నాసాభ్యంతరచారిణౌ. యతేంద్రియమనో బుద్ధిః మునిర్మోక్షపరాయణః. విగతేచ్ఛా భయక్రోధో యః సదా ముక్త ఏవ సః. భోక్తారం యజ్ఞ తపసాం సర్వలోకమహేశ్వరం. సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతిమృచ్ఛతే. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణ
हरे कृष्णा कृष्ण कृष्ण हरे राम राम हरे हरि हरि राम हरि हरे कृष्णा माता जी। चलो स्टार्ट। हरे कृष्णा। Prabhuji, yes, Prabhuji, Hare Yes. Krishna. ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनास्थितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निश्चाक्रियः यं सन्न्यासमिति प्राहो योगं तं विद्धि पाण्डव। नः सन्न्यस्य संकल्पो योगो भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धारेदेत्मनात्मानं नात्मानमवसाधयेत् आत्मैव आत्मनो बन्धुः आत्मैवारिपुरात्मनः बन्धुरात्मात्मनस्तैस्य येनात्मैवानात्माजितः अनात्मानस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनाम् सुहृन्मित्रुदासीनः मध्यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानां रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युच्रितं नातिनीचं शैलाजिनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगमात्मविशुद्धये समङ्गाय शिरोग्रीवं धारयान्यचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशाश्च नवलोकयन् प्रशान्तात्मविगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत मत्परः इन्द्रन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नत्यस्नातस्तु योगोस्ते न चैकान्तमनश्रतः न चादिस्वप्नशीलस्य जाग्रतो निभचार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहात् सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्यात्मनि तुष्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगा वियोगं योगसंहितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसां संकल्पप्रभवान् कामान् त्यक्त्वा सर्वनशेषतः
మనసైవేంద్రియగ్రామం వినియమ్య సమం తదః శనైశనైరుపరమేత్ బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంతం మనః కృత్వా న కించిదపి చింతయేత్ యతో యతో నిశ్చరతి మనశ్చంచలమస్థిరం తతస్తదో నియమ్యేతత్ ఆత్మన్యేవ వశం నయేత్ ప్రశాంతమానసం హేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరాజసం బ్రహ్మభూతమకల్మషం యుంజన్నేవం సదాత్మానాం యోగీ విగతకల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే సర్వభూతస్థమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మా సర్వత్ర సమదర్శనః యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సజమే న ప్రణశ్యతి సర్వభూతస్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వథా వర్తమానోపి స యోగీ మయి వర్తతే ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి అర్జున సుఖం వాయాది వా దుఃఖం స యోగీ పరమో మతః అర్జున ఉవాచ యో మాం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం చంచలం హి మనః కృష్ణ ప్రమాథీ బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం శ్రీ భగవాన్ ఉవాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే అసంయతాత్మనో యోగో దుష్ప్రాపా ఇతి మే మతిః వశ్యాత్మనా తు యతతా శక్యో వాప్తుముపాయతః అర్జున ఉవాచ ఐతి శ్రద్ధయోపేతో యోగాచ్చలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాంగతిం కృష్ణ గచ్చతి కచ్చిన్నో భయ విభ్రష్టః ఛిన్నాభ్రమివ నశ్యతి అప్రతిష్టో మహాబాహో విమూఢో బ్రహ్మణపతిం ఏతన్మే సంశయం కృష్ణ చేత్తుమర్హస్య శేషతః తదన్య ససంశయశ్చాస్య చేత్తా నహ్యుపపద్యతే శ్రీ భగవాన్ ఉవాచ పార్థానైవేహ నాముత్ర వినాశస్తస్య విద్యతే నహి కళ్యాణకృత్ కశ్చిత్ దుర్గతిం తాత గచ్చతి ప్రాప్య పుణ్యకృతాం లోకాన్ ఉషిత్వా సహస్రదీస్తమాః సుజీనాం నిమదాంగే యోగభ్రష్టోభిజాయతే అథవా యోగినామేవాం కులే భవతి ధీమతాం ఏతద్ధి దుర్లభతరం లోకే జన్మ యదీదృశం తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహికం యతతే చ తతో భూయః సంసిద్ధో కురు నందన పూర్వాభ్యాసేన తేనైవ క్రియతే హ్యవశో విసః జిజ్ఞాసురపి యోగస్య శబ్ద బ్రహ్మాది వర్తతే ప్రయత్నాద్యతమానస్తో యోగీ సంశుద్ధ కిల్బిషః అనేక జన్మ సంసిద్ధః తతో యాతి పరాంగతిం తపస్విభ్యోధికో యోగీ జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగీ తస్మాద్యోగీ భవార్జున యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః ఓం తత్సద్ ఇది శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే ఆత్మసంయమయోగో నామ షష్ఠోధ్యాయః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణ కృష్ణ హరే హరే, రామ హరే రామ రామ హరే హరే.
जय श्री कृष्णा दीदी। Yes, Mataji, go ahead. हाँ हाँ, हरे कृष्णा। ओ चले स्टार्ट दी। Yes, चले yes, स्टार्ट। continue, Mataji. हाँ। Continue. ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगैर्युञ्जन्मदाश्रयः असंशयम्। Mataji, you can unmute and start, Mataji. हाँ। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदौ वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टदा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यैरन्धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः के पौरुषनृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनम्। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितम्। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु ते मयि। त्रिभिर्गुणमयैर्भावैर्येभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्येष गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञान आसुरं भावमाश्रिताः।
चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्तार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानि नित्ययुक्ता एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैते ज्ञानी त्वात्मैव मे मतम् आस्तितः स हि युक्तात्मा मामेवानुत्तमां गतिम् बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समहात्मा सुदुर्लभः कामैस्तैस्तैहृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्तन्नियममास्ताय प्रकृत्या नियताः स्वया यो यो यान्तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति यामपि अव्यक्तौ व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो मामाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्व मोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते त्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विधुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः। हरे कृष्ण हरे कृष्ण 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 हरे कृष्ण हरे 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 राम राम हरे हरे राम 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 हरे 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 कृष्ण कृष्ण हरे राम कृष्ण हरे कृष्ण राम कृष्ण राम राम हरे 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 राम हरे राम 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 हरे हरे। हरे कृष्ण माताजी। हरे Yes, continue. ओम श्री परमात्मने नमः। अथ अष्टमोऽध्यायः अक्षर ब्रह्म योगः। अर्जुन उवाच
किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गः कर्म संगीतः अधिभूतं क्षरो भावः पुरुषश्चादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बरः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारं मनोरणीयां स मनुस्मरेद्यः सर्वस्य ध्यातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो विदन्ति विशन्ति यद्ध्यातयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षि सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर्ध्याधायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य तु पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः अब्रह्मभुवनार्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां तेहो रात्रविदो जनाः अव्यक्ताद्वयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामः स एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मास्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गति ह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैति स्मृति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगे परं स्थानमुपैति चाद्यम् ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे
अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे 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 राम हरे राम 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 हरे राम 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 हरे हरे हरे, हरे राम हरे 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 राम हरे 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 कृष्ण कृष्ण हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण कृष्ण हरे हरे, हरे राम। सौरभ मित्तल। हरे कृष्णा माता जी। यस प्रभु जी, हरे कृष्ण। Shall I start? यस यस। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अतः श्री भगवत गीता यथारूप चैप्टर नंबर 9 द मोस्ट कॉन्फिडेंशियल नॉलेज द परम गुह्य ज्ञान। श्री भगवान उवाच इदं तु ते गुह्यतम प्रवक्ष्यामयन्न सूयवे ज्ञानं विज्ञानं सहितं यज्ञात्वा मोक्ष्यसे अश्रुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यावक्ष्यमगमं धर्म्यं सुसुखं कर्तव्यम् अयम्। अश्रद्धाना पुरुषा धर्मस्यास्य स परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसारं वर्तमनि। मया तत्मिदं सर्वं जगत् अव्ययमक्तं मूर्तिना मतस्थानि सर्वभूतानि न चाहं तेषां वस्थिता न च मतस्थानि भूतानि पश्य मे योगिमेश्वरम् भूतभृन्नं च भूतस्थो मम आत्मा भूतभावना। यथाकाशि स्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मतिस्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकाम् कल्पक्षये पुनस्तानि कल्पादो विसृजाम्यहम् प्रकृतिं स्वां वष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृतस्त्र मम वशं प्रकृतेश्वशात्। न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनसक्तं तेषु कर्मसु मया दक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते। अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावं जानन्तो मम भूतेम् ऐश्वरम्। मोगाशामोगकर्माणो मोगज्ञानाविचेतसा राक्षसीमम् आसुरीं च प्रकृतिं मोहिनी श्रिता महात्मानस्तु मां प्रार्थ्यं देवीं प्रकृतिम् आश्रिता भजन्ते अनन्यमनसो ज्ञात्वा भूतादिम् अव्ययम् सततं कीर्तयन्तो मां यततंश्च दृढव्रता नमस्यतंश्च मां भक्त्या नित्ययुक्ता उपासते। ज्ञानयज्ञेन चाप्यन्ते यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तुरहं यज्ञा स्वदा अहम् औषधम् मंत्रो अहमेव ज्ञाम् इग्रियम् हूतम् पितामहस्य जगतो माता धाता पितामह वेद्यं पवित्रम् ओंकारम् ऋक्साम यजुर्वेदं च गतिर्भर्ता प्रभु साक्षी निवासा शरणं सुहृता प्रभवा प्रलया स्थानं निधानं बीजम् अव्ययम् तपाम्यहम् अहमं वर्षं निगृह्य सृजामि च अमृतं चैव मृत्युश्च सदसञ्चानम् अहम् अर्जुनम्
सविद्या माम सोमपा उत्पापाय ज्येष्ठा स्वर्गवन्ती प्रार्थयन्ते ते पुण्यमासात् सुरेन्द्रलोक मश्रन्ति दिव्यन आदि दिनवे देवे भोगेन ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्यमर्त्यलोकं विशन्ति एवं त्रिधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्रित्वयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये अप्यनाम देवता भक्ता यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेये यजन्ते विधि पूर्वकम् अहमि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामि अभिजानन्ति तत्त्वेनात्वे अश्वन्ति ते यान्ति देवव्रता देवन्ति पितृस्यान्याति पितृव्रता भूतानि यान्ति भूतेज्या यान्ति मध्वजिनो अपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तद अहं भक्त्यो अप्रयश्नुमामि प्रयात्ममानना यत् करोषि यदश्चासि यजुहोषि ददासि यत् पश्यासि कौन्तेये तत् कुरुष्व मदर्पणम् शुभ्रा अशुभ फलरेवं मोक्षसे कर्म बंधना संन्यास योग युक्तात्मा विमुक्तो मामुपश्यसि समो अहं सर्वभूतेषु न मैं द्वेष्यो अस्ति न प्रिया ये भजन्ति तु मां भक्त्या मयि ते तेषु चाप्यहम् अपि तेषु दुराचारे भजते माम् अनन्यभाव साधुरेव च समन्तव्य समज्ञा व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शच्वर शान्तिं निगच्छति कौन्तेये प्रतिजानीहि न मे भक्ते प्रणश्यति मां हि पार्थिव्यपाश्रित्य ये अपि सुपापयोनये स्त्रियो वैश्या तथा शूद्रा ते सपि यान्ति परां गतिम् हि पुनर्ब्रह्मणां पुण्या भक्ता राजर्षि स्थिता अनित्यं सुखं लोकमिमं प्राप्य भजस्व माम् मन्मना भव मद्मक्ता मज्जाजी मामं नमस्कुरु मामे वैश्यसि युक्तवात्मानं मत्परायणा इति श्री ओम श्री परमात्मने नमः इति श्री तत्सत् श्री ब्रह्मणो श्री उपनिषदो हरे कृष्णा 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 हरे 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 राम राम हरे राम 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 हरे हरे राम राम हरे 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 राम हरे राम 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 हरे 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 कृष्ण कृष्ण हरे कृष्ण राम हरे राम कृष्ण राम हरे राम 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 हरे हरे शिव कुमार प्रभु जी। हरे कृष्ण माता जी। यस हरे हरे कृष्ण कृष्ण माता जी। हरे कृष्ण कैरी ऑन। प्रभु थैंक यू माता जी। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अदेहत्व उद्गतेग श्री भगवंतर ऐश्वर्य श्री भगवान उवाच भूय एव महाबाहो शृणु परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुः सुरगणः प्रभवं न महर्षयः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजम् अनादिं च वेत्ति लोकमहेश्वरम्
असमूढः मर्त्येषु सर्वपापैर्प्रमुच्यते। बुद्धिर्ज्ञानम् असमोह क्षमा सत्यं दमः शमः सुखं दुःखं भव अभाव अभव भयं च अभयम् एव च अहिंसा समता तुष्टे दानम् यशो अयश भवन्ति भावभूतानां मत एव पृथग्विधः। महर्षिः सप्त पूर्वे चत्वारो मनवस्तथा मद्भवा मानसजाता एषा लोक इमं प्रजाः एतामैवोतिं योगं च मम यो वेत्ति तत्त्वतः स अविकल्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ति मां बुद्धभावसमन्वितः। मच्चित्तः मद्गतः प्राणः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सुतदयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषां योगानुकम्पार्थम् अहम् अज्ञानजं तमः न आश्रयामि आत्मभावस्तु ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवम् अजमेव आहुस्तं ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवो व्यासः स्वयं चैव ब्रवीषि सर्वमेतद्रुतं मन्ये यन्मां वदसि केशव न हि ते भगवन् मृत्युमेतद्देवानादानवः स्वयम् एवात्मानात्मानं वेत्तत्वं पुरुषोत्तमदेव जगत्पते वक्तुमर्हसि अशेषेण दिव्य हि आत्मविभूतय याभिर्विभूतिर्लोकानि इमान् तां वाप्य तिष्ठसि कथं विद्याम् अहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च भवेषु चिन्तोऽसि भगवन्मया विस्तरेण आत्मनो योगं युतिं च जनार्दन भूय कथय तृप्तिर्हि शृणुतो नास्ति मे अमृतम्। श्री भगवान् उवाच हन्तते कथयिष्यामि दिव्य हि आत्मबोधय प्राधान्यतः श्रेष्ठ नास्त्यन्तो न अस्त्यन्तो विस्तरस्य मे अहम् आत्मा गुणकेश सर्वभूताशयस्थितम् अहम् आदिश्य मध्यं च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुर्ज्योतिषामरव्यांशुमान् मरुत्तमस्मि नक्षत्राणाम् अहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासः इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्येषु यश्च रक्षसाम् वसुधाम्बवकश्चास्मि मेरुशिखरिणाम् अहम्
पुरोदशा च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीम् अहं स्कन्दः सरसाम् अस्मि सागरः महर्षीणां भृगुरहं गिरामि अस्मै एकाक्षरम् यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालय अश्वत्था सर्ववृक्षाणां देवर्षीणां च नारद गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैस्रवसम् अश्वानां विद्धिमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानाम् अहं वज्रं धेनूनाम् अस्मि कामधुक् प्रजनः च अस्मि कन्दर्पः सर्पाणाम् अस्मि वासुकिः अनन्तश्च अस्मि नागानां वरुणो यादसाम् अहम् पितॄणाम् आर्यमा च अस्मि यमसंयतामहम् प्रह्लाद च अस्मि दैत्यानां कलयतामहम् मृगाणां च मृगेन्द्रो अहं मृगाणां च मृगेन्द्रो अहं वैनतेय पक्षिणां पवनपोतम् अस्मि रामशत्रुभृताम् अहं जषणां मकरश्चास्मि स्रोतस्साम् अस्मि जाह्नवी सर्गाणामादिर अनन्तश्च मध्यं चैव अहम् अर्जुन अध्यात्मविद्या विद्यानां वादा प्रवदताम् अहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वसमासिकस्य च अहम् एव अक्षयकालो ततहं विश्वतोमुखः प्रत्यु सर्वहरश्च अहम् उद्भवश्च भविष्यताम् कीर्ति श्रीर्वाक्च नारिणां सुरतिर्मेधा धृतिः क्षमः बोत्साम तथा साम्नां गायत्री छन्दसामहम् मासानामागचेषो अहम् अहं ऋतूनां कुसुमाकरः द्यूतं चिरयताम् अस्मि तेजस्विनाम् अहं जयो अस्मि व्यसायो अस्मि सत्वं सत्त्ववताहम् देवोऽस्मि प्राणवान् मुनीनाम् अहं व्यास कवीनाम् उशना कविः दण्डोदमयताम् अस्मि नीतिरस्मि जीशितम् मौनं च एवास्मि गुह्यानाम् ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहम् अर्जुन न तदस्ति विना यस्मान् मया भूतं चराचरं नान्तस्मि मम दिव्यानां युवतीनां परन्तप येष तद्देशतः प्रोक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्तसत्त्वं श्रीमदोर्जितम् एव वा तदेवावगच्छत्वं मम तेजोंश सम्भवम्
अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्यहं कृत्स्नम् एकांशेन स्थितो जगत्। ओम तत्सत् इति श्रीमद्भगवद्गीता गीतासु उपनिषत्सु ब्रह्म विद्यायां हरे राम Hare कृष्ण कृष्ण Krishna, हरे Hare हरे Krishna, हरे Krishna राम Krishna, हरे Hare राम Hare, राम Hare राम Rama, हरे Hare हरे Rama, Hare हरे Rama, हरे Hare हरे Rama, हरे Hare राम Hare, हरे Hare राम राम Rama, राम Krishna हरे हरे Krishna, Hare Hare, Hare राम Rama, हरे Hare हरे Hare, Hare Rama, Hare Rama, Hare Krishna, Hare Krishna, Krishna Krishna. हरे राम राम हरे। मीनाक्षी माताजी। हरे कृष्ण माताजी, दंडवत हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ श्रीमद् भगवद गीता एकादशोऽध्यायः विश्वरूपसन्दर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया तत्त्वः कमलपत्राक्ष महात्म्यमपि चाव्ययम्। एवमेतद्यदात्तत्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयाम्यात्मनमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतानि च। पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत। इहैकस्तं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः। ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्मानमीशं कमलासनस्थं ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहोदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तं न मध्यं न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप। त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परं निधानं त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वां पुरुषो मतो मे। अनादिमध्यान्तरनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम्। द्यावा पृथिव्योरिदरन्तरं हि व्याप्तं त्वयेकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रं तदेव तवेदं लोकत्रयं प्रव्यथितं महात्मन्। अमीहि त्वां सुरसङ्घा विशन्ति
केचिद्भीतः प्राञ्जलयो गृह्णन्ति स्वस्तित्युक्त्वा महर्षि सिद्धसङ्घाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेश्विनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्ष्यन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुरुपादं बहूदरं बहुदंष्ट्राकरालं दृष्ट्वा लोकः प्रव्यथितास्तथाहम् नभः कृशं दीप्तमनेकवर्णं व्याप्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो दंश्राकरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वैः सहैवावनिपालसङ्घैः भीष्मो द्रोणः सूतपुत्रस्तथासौ सहस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाना विशन्ति दंश्राकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं जलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समुद्रवेगाः लेलिह्यसेग्रसमानः समन्तान् लोकान् समग्रान् वदनैर्जलद्भिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्रः प्रतिपन्ति विष्णु आख्याहि मे को भवनुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपि त्वां न भविष्यन्ति सर्वे ये अवस्थिताः प्रत्यनीकेषु योधाः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धं मयैवैते विहितः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयद्रथं च कर्णं तदान्यानपि योधवीरान् मया हत्वं जहिमा व्यधिष्ठाः युध्यस्व चेतासि रणे सपत्नान् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सगद्गदं भीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः कस्माच्च तेन न मेरन्महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमो अग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वां प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽनपि नमो नमस्ते नमः पुरस्तात् पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति
अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासाद्धमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोदवाप्यच्युत तत्समक्षं तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान् न त्वत्समो अस्तभ्यधिकः कुतोऽन्यो लोकत्रये अपि अप्रतिमः प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मेढ्यं पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियायार्हसि देव सोढुम् अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनेव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञादयनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्यमहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यथा मा च विमूढभावो दृष्ट्वा रूपं घोरमीदृङ्ममेदं व्यपेतभिः प्रीतमनः पुनस्त्वं तदैव मे रूपमिदं प्रपश्य सञ्जय उवाच इत्यर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवा अप्यस्य रूपस्य नित्यं दर्शिनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन न चेजया शक्यं एवेविधो द्रष्टुं दृष्टवानपि मां यथा भक्त्या त्वनन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परं तप मत्कर्म कृन्मत्परमो मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यस्य मामेति पाण्डवा ओम तत्सदिति इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूप संदर्शन योगो नाम एकादशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे हरे कृष्ण हरे कृष्ण राम कृष्ण हरे राम राम हरे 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 राम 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 हरे हरे राम हरे राम राम हरे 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 राम कृष्ण राम हरे हरे Krishna. Should I start? Yes, Hare Krishna. Hare Krishna. Om Shri Paramatmane Namaha. श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमो मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम्
दुःखं देहवर्भिर्वाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मन आधत्स्व मयि बुद्धिन्न विषे निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः माममिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्ययः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमदम् यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन हरे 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 राम हरे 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 कृष्ण हरे राम हरे कृष्ण हरे राम हरे हरे जिग्ना पटेल माता जी हरे हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ त्रयोदशोऽध्यायः। अर्जुन उवाच प्रकृतिं च पुरुषं चैव Unmute yourself, Mataji. Sorry. हरे कृष्ण माताजी। Hare Krishna. ओम श्री परमात्मने नमः। श्रीमद् भगवद गीता अथ त्रयोदशोऽध्यायः। अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रक्षेत्रज्ञमेव च एतद् वेदितुमिच्छामि ज्ञानज्ञेय च केशव। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञ चापि मां विद्धि
सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तत् तत्क्षेत्रं यच्च यादच्च यद्विकारी यतश्च यत् सच्च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिः बहुधा गीतं च छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचरः इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः एतत् क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदभित्वम् अहिंसा क्षान्तिराजवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःखदोषानुदर्शनम् असक्तिर्न विश्वङ्कः पुत्रदार गुहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जन्म संसिदे अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभूतैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विश्रितम् इति क्षेत्रं तथा ज्ञाने ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञानाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विद्यादादियुभावपि विकारांश गुणश्चैव वित्ति प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुक्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसत्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेति पुरुषं प्रकृतिं च गुणे सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्यैव मृत्युं श्रुतिपरायणः यावत् स जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ
समं समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यतस्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समावस्थितमीश्वरं न हिन्नसत्यात्मनात्मानं तत्तो याति परां गतिम् प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा ब्रूत पृथग्भावम् एकस्थमनुपश्यति तत् एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान्निर्गुणत्वात् परमात्माह्यमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा स्वर्गतं सोक्षमयाद् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नल्लोभमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अनन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु हरे कृष्ण हरे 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 कृष्ण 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 राम राम हरे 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 राम हरे हरे राम राम हरे राम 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 हरे राम हरे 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 कृष्ण हरे कृष्ण कृष्ण हरे राम हरे राम कृष्ण राम हरे हरे कृष्ण राम हरे कृष्ण राम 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 हरे हरे राम हरे हरे राम कृष्ण राम हरे हरे कृष्ण हरे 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 राम हरे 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 राम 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 हरे राम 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 हरे हरे ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानाज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः। इदं ज्ञानमुपाश्रित्य मम सार्धर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यधन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भन्तताम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजः प्रतः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसङ्घेन बध्नाति ज्ञानसङ्घेन चानक रजोरागात्मकौ विद्धि तृष्णासङ्घसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे सञ्जयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञाने यदा तथा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृते परधर्षप अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृते गुरुनन्दन यथा सद्द्वे प्रवृद्धे तु प्रलये याति देहभृत्
तमविधा लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते ततः प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् सद्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सद्वस्था मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृद्धिस्था अतो गच्छन्ति तामसाः नान्यं गुणेभ्यः यथा द्रष्टानुपश्यति गुणेभ्यश्च परवेति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीं देही देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणातीतान् अतीतो भवति प्रभो किमाचारः कथञ्चैतां स्त्रीन् गुणान् त्रिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न वृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव यो वदिष्ठति नेङ्कते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रियार्प्रियो धीरस्तुल्यनिन्दात्म सौस्तुतिः मानापमान योस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते मां च यो व्यभिचारेण भक्तियोगेन सेवते स गुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम कृष्ण हरे कृष्ण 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 हरे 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 राम राम हरे हरे राम राम हरे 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 कृष्ण हरे राम हरे हरे राम राम हरे राम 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 हरे हरे कृष्ण ओम श्री कृष्ण परमात्मने नमः। अथ पंचदशोऽध्यायः पुरुषोत्तमप्राप्तियोगः। श्रीभगवान् उवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाला अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गैर्गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामा परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयत् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयान् उपसेवते
उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्छाग्नौ तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो माम् एवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमप्राप्तियोगो नाम पञ्चदशोऽध्यायः हरे कृष्ण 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 Hare कृष्ण Krishna, हरे Krishna हरे Hare Hare, राम Hare राम Rama, हरे Hare राम Rama, Rama हरे Rama, Hare Hare, हरे Hare हरे Krishna, हरे Hare Krishna, हरे Krishna राम Krishna, राम Hare राम Krishna, हरे Hare हरे Hare. Krishna, Hare Krishna Mataji, हरे कृष्ण माता Hare Krishna. Om Namo Bhagavate Vasudevaya. Om Sri Krishna Paramatmane Namaha. Ada Shodasodhyayah Devasura Sambat Vivaga Yogaha. श्री भगवानुवाच अभयं सत्त्वसंशुद्धिर् ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तव आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेषु लोलुप्तम् आर्दवम् ह्रीरचाबलम् तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं देवी अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुषमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं देवी सम्पद्विमोक्षाय निबन्धयासुरीमता मासुजा सम्पदं देवी अभिजातोऽसि पाण्डव द्वौ भूतसर्गो लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश प्रोक्ता आसुरं वार्त मे शृणु प्रवृत्तिं च निवृत्तिं च ज्ञानाना विदुरासुराः न सौजं नापि च चारो न सत्यं तेषु विद्यते असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एदां दृष्टिमवष्टभ्य नष्टात्मनो अल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमदन्निधाः मोहगृहीत्वा सद्ग्राहान् प्रवर्तन्ते शुचीवृताः चिन्तामपरिमेयां च प्रलयान्तमुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अज्ञायेनार्थसञ्चयान् इदमध्ये मया लब्धम् इदं प्राप्स्ये मनोरथम् इदमस्तीदमभि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुर्हनिषे चापरानपि ईश्वरो अहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवान् अस्मि
कोऽन्यस्ति सदृशो मया यस्येदासामि मोदिष्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्त मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषुजो आत्मसम्भावितस्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञस्ते दम्भेन विधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः ममात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं दिशदा क्रूरान् संसारेषु नराधमान् क्षिप्यामजस्रमशुभान् आसुरीषेव योनिषो आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति तमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तदा लोभः तस्मादेत्रं त्रयं त्यजेत् एतद्विमुक्त कौन्तेय तस्मात् समोदारेस्त्रवेद् नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिं यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्माच्छास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसे। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे दैवासुर संपद् विभाग योगो नाम षोडशोऽध्यायः। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण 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 हरे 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 राम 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 हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम हरे राम कृष्ण राम हरे हरे कृष्ण हरे हरे राम। हरे कृष्ण। ओम नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुन निश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहारा सात्विकप्रियाः कट्वां ललवणात्युष्णा तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टाः दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठा तं यज्ञं विद्धि राजसं। विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरु प्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते।
मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवं मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेऽनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्राह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे तत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे राम हरे राम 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 हरे हरे कृष्ण हरे राम हरे राम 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 हरे राम राम हरे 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 कृष्ण कृष्ण हरे हरे कृष्ण माता जी। यस प्रभु जी। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्रीभगवानुवाच काम्यानं कर्मणान्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपःकर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदानतपःकर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। नियतस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागस्तामस परिकीर्तितः। दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सकृत्वा राजसं त्यागन् नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव तत्यागः सात्विको मतः। न द्वेष्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। न हि देवभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागीनां प्रेक्ष्य न तु सन्न्यासिनां क्वचित्। पञ्चैतानि महाबाहो कारणानि निबोध मे
सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणै च पृथक् विधम् विविधाश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत्कर्म प्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यति कृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते अत्वापि स इमान् लोकान् न हन्ति न निबध्यते ज्ञाने जयं परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसंख्यानि यथा वच्छृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तं विभक्तिषु तज्ज्ञानं विद्धि सात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विदान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृत्स्नवेदस्मिन् कार्ये सक्तमय हैतुकम् अतत्वार्थवदल्पं च तत्तामसमुदाहृतम् नियतं सङ्गरहितम् अरागद्वेषतः कृतम् अपलप्रेप्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासन् तद्राजसमुदाहृतम् अनुबन्धं क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो न संवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फलप्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजस्वपरिकीर्तितः अयुक्तप्राकृतस्तब्धः शठो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतेश्चैव गुणस्तत्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थ सात्विकी यया धर्मामधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसा वृता सर्वार्थान् विपरीतां च बुद्धिः सा पार्थ सामसी धृत्या यया धारयते मन प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या वृत्तिः सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसंगेन फलाकांक्षी वृत्तिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा वृत्तिः सा पार्थ तामसी सुखं त्रिधानि त्रिविधं शृणु मे भरतर्षभ अभ्यासभ्रमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणेमामृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं
तत्तामसमुदाहृतम् न तदस्ति प्रतिमं यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यथेभिः स्यात् त्रिदुर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवै गुणैः शमोदमस्तपश्चौचं शान्तिरार्जमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्म कर्म स्वभावजम् शौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजम् स्वे स्वे कर्मण्यभिरत संसिद्धिं लभते नरः स्वकर्मनिरतसिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मास्वनिश्चितात् स्वभावनीतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र हितात्मा विगतस्पृहः नैष्कर्मसिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासीनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दाधीनि विषयां त्यक्त्वा रागद्वेषौ युधस्य च युक्तसेवी लघ्वाशी यथा वाक्कायमानसः ज्ञानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममश्चान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचते न काङ्क्षति नमः सर्वेषु भूतेषु मद्भक्तिं लभते परां भक्त्या मां विजानाति यावन् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात् वाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अत चेत्त्वमहङ्कारान् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न ज्योत्स्य इति मन्यसे नित्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणां कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् ईश्वर सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद् गुह्यतरं मया विमृश्यैतद्दशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूय शृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मध्याजिमां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन
न चाशुश्रूषवे वाच्यं न च मां योऽभ्य सूयते य इमं परमं गुह्यं मद्भक्त्वेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्य प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभान् लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदे च श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोह प्रणस्तस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धात् त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिमश्रौषम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद्गुह्यमहं परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयितः स्वयं राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् पश्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा निर्तिर्मतिर्मम ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः ओम श्री कृष्णार्पणमस्तु हरे कृष्ण हरे कृष्ण हरे कृष्ण हरे राम हरे राम राम हरे राम राम हरे राम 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 हरे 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 कृष्ण राम हरे हरे राम राम कृष्ण राम हरे कृष्ण हरे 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 राम राम हरे राम राम हरे राम हरे राम हरे राम राम हरे राम हरे राम हरे राम कृष्ण हरे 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 राम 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 हरे हरे राम राम हरे कृष्ण हरे हरे कृष्ण वृंदा माता जी नलिनी माता जी माता जी हरे कृष्ण यस माता जी बोलिए माता थैंक्स गिविंग बोल दो ना जी thank you one and all for taking part in this Bhagavad Gita recitation on this Bhishma Ekadasi today. We also thank Namnishta Prabhuji for giving us this opportunity to sing this song Bhagavad Gita for the pleasure of Lord Krishna. So let us all chant 3 times Hare Krishna Maha Mantra and we'll end the session. Giving unmute option to everybody. हरे हरे राम हरे हरे कृष्ण राम कृष्ण कृष्ण